सर्वेभ्यः नमस्कारः। शुद्धिकौमुदी कक्षां प्रति सर्वेषां हार्दं स्वागतम्। आदौ मङ्गलं कुर्मः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। पुनः वदामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। यथा भवन्तः सर्वे जानन्ति एव, एषा कक्षा शुद्धिकौमुदी इति ग्रन्थम् अधिकृत्य प्रवर्तमाना कक्षा। शुद्धिकौमुदी इति ग्रन्थः भवद्भिः सर्वैः ज्ञातः एव। अस्यां प्रथमकक्षायां शुद्धिकौमुदी इति ग्रन्थस्य प्रवृत्तिः किमर्थं जाता, शुद्धिकौमुदी इति एतादृशस्य ग्रन्थस्य का आवश्यकता, शुद्धिः नाम का, व्याकरणस्य सामान्यपरिचयः इत्यादयः केचन विषयाः मया अत्र प्रस्तूयन्ते। एकैकशः मन्दं मन्दं विषयान् पश्यामः। शुद्धिकौमुदी इति अस्य ग्रन्थस्य कर्ता विद्वान् जनार्दन हेगडे महोदयः। सः ग्रन्थकारः अस्य ग्रन्थस्य प्रस्तावनायां प्रास्ताविकरूपेण कानिचन वचनानि वदति। तानि वचनानि वयं पश्यामः। अयं ग्रन्थः व्याकरणप्रयोगाणां विषये प्रवर्तमानः ग्रन्थः इत्यतः आदौ व्याकरणम् इति विषये किञ्चित् पश्यामः। व्याकरणाध्ययनस्य किं प्रयोजनम् इति प्रश्ने अयं विनोदपूर्णः श्लोकः स्मरणीयः। यद्यपि बहुनाधीशे ग्रन्थान् तथापि पठपुत्र व्याकरणं स्वजनः श्वजनो माभूत् सकलः शकलः सकृत् शकृत्। पिता पुत्रं प्रति वदति, भवान् बहून् ग्रन्थान् अध्येति वा न वा चिन्ता मास्तु, किन्तु व्याकरणाध्ययनं भवता अवश्यं करणीयम्। व्याकरणाध्ययनस्य किं प्रयोजनम् इति चेत् स्वजनः श्वजनः माभूत्। स्वजनः इति भवता उच्चारणीयं ज्ञातव्यं वा, श्वजनः इति भवान् न वदेत्। तथैव सकलः इति वक्तव्यं, शकलः इति न वदेत्। यदि शब्दाः सम्यक् न उच्चार्यन्ते महान् अर्थभेदः भवति। स्वजनः इत्यस्य अर्थः आत्मीयः स्वकीयः जनः इति, श्वजनः इत्यस्य तु विपरीतः अर्थः। तथैव सकलः इत्यस्य सर्वम् इत्यर्थः, शकलः इति अर्थः स्यात् विपरीतः इति। एतदर्थं व्याकरणम् अध्येतव्यम् इति पिता पुत्रं प्रति कथयति। व्याकरणाध्ययनं किमर्थम् इति एवं वयं ज्ञातवन्तः। तर्हि व्याकरणं नाम किं? किं नाम व्याकरणम् इति चेत् व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणम्। व्याकरणेन किं क्रियते? शब्दानां व्युत्पादनं क्रियते। अत्र अस्माभिः भ्रमः न करणीयः। व्याकरणेन शब्दानाम् उत्पादनं न क्रियते, व्युत्पादनं क्रियते। शब्दस्य व्युत्पत्तिः क्रियते। व्युत्पत्तिः नाम का इत्युक्ते प्रकृतिप्रत्ययादिभिः शब्दस्य व्युत्पत्तिः क्रियते। तदेव व्याकरणेन साधुत्वनिष्पत्तिः क्रियते। साधुत्वनिष्पत्तिः तर्हि सा कथं भवति इत्युक्ते असाधुशब्देभ्यः साधुशब्दानां पृथक्करणं व्याकरणेन क्रियते इति व्याकरणस्य एतत् सामान्यतः स्वरूपम्। एषः ग्रन्थः शुद्धिकौमुदी इति वयं सर्वे जानीमः।
तस्य ग्रन्थस्य अत्र चिन्तनं प्रचलति। शुद्धिकौमुदी इति एतस्य ग्रन्थस्य प्रवृत्तौ शुद्धिः इति पदमस्ति। भाषायां शुद्धिः अस्माभिः चिन्तनीया। किमर्थं शुद्धिचिन्तनं क्रियते इति प्रश्नः। अत्र प्रायः सर्वेषां हस्ते पुस्तकम् अस्ति इति चिन्तयामि। अस्य पुस्तकस्य प्रास्ताविकं किञ्चित् इति द्वितीये पुटे आरब्धं। तत्र अयं श्लोकः दृश्यते, भवद्भिरपि द्रष्टुं पुस्तके शक्यते। शास्त्रेषु नैपुणी येषां तेऽपि मुह्यन्ति कुत्रचित्, किं पुनः शिक्षमाणानां वाक्प्रपञ्चो विलक्षणः। किं शुद्धं किम् अशुद्धं स्यात् इति कष्टं विवेचनं, तस्मात् एषा आलम्बयष्टिः प्रकृता शुद्धिकौमुदी। शास्त्रेषु प्रायः एषा परम्परा भवति। कश्चन ग्रन्थः आरभ्यते चेत् तस्य ग्रन्थस्य किं प्रयोजनम् इति आदौ चिन्तनं क्रियते। अत्र श्लोकस्य अन्ते वयं पश्यामः, प्रकृता शुद्धिकौमुदी, एषा शुद्धिकौमुदी, अयं शुद्धिकौमुदी इति ग्रन्थः आरब्धः प्रकृतः अस्ति। किमर्थम् एषः ग्रन्थः रचितः इति चेत्, शास्त्रेषु नैपुणी येषां तेऽपि मुह्यन्ति कुत्रचित्, येषां शास्त्रज्ञानां, शास्त्रं ये सम्यक् अधीतवन्तः इति तादृशानां शास्त्रेषु नैपुण्यं येषाम् अस्ति, तेऽपि मुह्यन्ति कुत्रचित्। कुत्रचित् तेषामपि भ्रमः वा अन्यथा अन्यथा कथनं वा भवति व्याकरण उदाहरणविषये। किं पुनः शिक्षमाणानां वाक्प्रपञ्चो विलक्षणः। यदि शास्त्रेषु नैपुण्ययुक्तानां जनानामेव एषा स्थितिः चेत्, व्याकरणं ये आरम्भतः पठन्ति ते पुनः शिक्षमाणानां, नूतनतया ये व्याकरणं पठन्ति तेषां का गतिः स्यात्। अयं वाक्प्रपञ्चः, यतः अयं वाक्प्रपञ्चः अत्यन्तं विलक्षणः, तत्र क्लेशः। कः क्लेशः? शुद्धं रूपं किम् अशुद्धं रूपं किम् इति विवेचनं कष्टं स्यात्। अतः एषा शुद्धिकौमुदी आरब्धा। तादृशानां कृते एषा आलम्बयष्टिः, एषा अयं ग्रन्थः तेषां कृते आलम्बनरूपेण अस्ति इति ग्रन्थकारः ग्रन्थस्य आदौ कथयति। एतदर्थं शुद्धिचिन्तनं क्रियते इति एतस्य ग्रन्थस्य प्रयोजनम् अस्मिन् श्लोके उक्तमस्ति। ग्रन्थस्य आरम्भे ग्रन्थकारः चिन्तयति। दोषयुक्तानि पदानि प्रयुक्तानि चेदपि अर्थबोधः तु भवति बहुधा। तर्हि शुद्धमेव किमर्थं, शुद्धानि पदानि एव किमर्थं प्रयोक्तव्यानि इति चेत्, तत्र शब्दसाधुत्वं नाम किम् इति विषये आदौ किञ्चित् चिन्तनं कुर्मः। भर्तृहरेः वाक्यपदीये एषा पङ्क्तिः अस्ति, ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः। तस्मात् पूर्वम् अस्माभिः द्रष्टव्यं, चिन्तनीयं च, शब्दाः द्विविधाः, साधुशब्दाः असाधुशब्दाश्च। साधुशब्दाः इत्युक्ते ते व्याकरणरीत्या शुद्धाः शब्दाः, ते साधुशब्दाः। ये व्याकरणरीत्या शुद्धाः शब्दाः न, ते असाधुशब्दाः। अतः एतादृशं यत् उक्तं साधुशब्दः इति, शब्दसाधुत्वम् इति, तद्विषये वयम् इदानीं पश्यामः। ये असाधुशब्दाः ते एव अपशब्दाः इति उच्यन्ते। भर्तृहरेः एतद्वाक्यमस्ति,
ते साधुष्वनुमानेन प्रत्ययोत्पत्तिहेतवः इति। प्रत्ययः इत्यस्य अर्थः ज्ञानम् इति। ते इत्यस्य अर्थः ते अपशब्दाः इति। तस्य अस्य श्लोकपङ्क्तेः अधः अर्थः अपि उक्तः अस्ति। ते अपशब्दाः साधुशब्दानां स्मरणेन ज्ञानोत्पत्तेः कारणानि भवन्ति। अतः यद्यपि अपशब्दाः इत्युक्तं, ते अपशब्दाः अपि साधुशब्दानां स्मरणं कुर्वन्ति इति। तेपि ज्ञानोत्पत्तेः कारणम्। साधुशब्दः प्रयोक्तव्यः आसीत्, किन्तु असाधुशब्दः प्रयुक्तः, सः एव अपभ्रंशः इति उच्यते। सः अपभ्रंशः अपि साधुशब्दं स्मारयति इति कारणात् तस्यापि अर्थस्य प्रतीतिः भवति। अयं श्लोकः अपि वाक्यपदीये अस्ति। एवं साधु प्रयोक्तव्ये योपभ्रंशः प्रयुज्यते तेन साधु व्यवहितः कश्चिदर्थो विधीयते इति। यत्र साधुशब्दः प्रयोक्तव्यः आसीत् तत्र अपभ्रंशः प्रयुज्यते चेत् साधुशब्दस्य स्मरणस्य कारणतः अर्थस्य प्रतीतिः नाम ज्ञानं भवति। एवञ्च साधुशब्दं विना अर्थबोधः भवति। अपशब्दद्वारा अर्थबोधः भवति खलु इति चेत् तत्रापि मूलं कारणं साधुशब्दस्य स्मरणम् एव। तत्रैव वाक्यपदीये अन्या अपि एषा श्लोकपङ्क्तिः अस्ति। साधुत्वज्ञानविषया सैषा व्याकरणस्मृतिः। एतद् व्याकरणशास्त्रं किमर्थं प्रवृत्तं? व्याकरणशास्त्रस्य प्रवृत्तेः किं प्रयोजनम् इति चेत् साधुत्वज्ञानविषया। एतद् व्याकरणशास्त्रं शब्दानां साधुत्वज्ञापनाय एव प्रवृत्तम्। अत्रैव वाक्यपदीये अन्यः अपि श्लोकभागः अस्ति। तस्मात् निबध्यते शिष्टैः साधुत्वविषया स्मृतिः। पाणिनिप्रभृतयः शिष्टाः नाम पाणिनिः इत्यादयः शिष्टाः ये मुनयः आसन् ते शब्द साधुत्वविषया स्मृतिः तस्मात् निबध्यते। शब्दानां साधुत्वनिमित्तमेव तैः एतादृशं व्याकरणशास्त्रं रचितम्। व्याकरणं विना किं न स्यात् इत्युक्ते तत्र वदति वाक्यपदीयकारः भर्तृहरिः, तत्त्वावबोधशब्दानां नास्ति व्याकरणादृते। व्याकरणं विना शब्दानां तत्त्वावबोधः न भवति। नाम शब्दसाधुत्वज्ञानाय व्याकरणविषये अन्यत् किमपि साधनं नास्ति इति। एताः श्लोकपङ्क्तयः अस्माभिः दृष्टाः शब्दसाधुत्वविषये। एवं तर्हि शब्दसाधुत्वम् इति बहुधा उक्तं। किं नाम शब्दसाधुत्वम् इति चेत् अत्र प्रथमः अंशः व्याकरणनियम अनुगुणत्वं। साधुत्वं नाम किम् इत्युक्ते यदि कश्चन शब्दः व्याकरणनियमस्य अनुगुणः भवति चेत् सः शब्दः साधुः इति वयं वक्तुं शक्नुमः। नाम किञ्चन सूत्रं भवेत् अथवा वार्तिकं भवेत् इति तादृशव्याकरणनियमाः सन्ति चेत् सः शब्दः साधुः इति वयं वदामः। अन्यत् किं वक्तुं शक्नुमः इत्युक्ते कोशाद्यनुगृहीतत्वम् इति साधुत्वस्य अन्यत् लक्षणम्। कोशकाराः वदन्ति
विंशत्याद्याः सतैकत्वे तासु चानवते स्त्रियः गुणेषु क्लादयः पुंसे गुणिलिङ्गास्तु तद्वति इति एताः पङ्क्तयः अमरकोशस्य। अमरकोशादिषु यदुक्तं भवति तस्य यदि पालनं क्रियते तदपि साधुत्वम् इति साधुत्वस्य एतत् अपरं लक्षणं कोशादि अनुगृहीतत्वं कोशसम्मतत्वम् इति वयं वक्तुं शक्नुमः। अपरं लक्षणमुक्तं साधुत्वस्य शिष्टप्रयुक्तत्वम् इति। लोके केचन शिष्टाः इति अस्माकं गौरवपात्राणि भवन्ति शिष्टाः इति महाभाष्यकारैः तेषां लक्षणमपि उक्तमस्ति। ते शिष्टाः यदि प्रयोगं कुर्वन्ति तर्हि अयं शब्दः साधुः इति वयं ज्ञातुं शक्नुमः। शिष्टप्रयुक्तत्वम् इति शिष्टप्रयुक्तत्वं साधुत्वम्। एवं साधुत्वस्य त्रीणि प्रमुखानि लक्षणानि वयं ज्ञातवन्तः। व्याकरण नियम अनुगुणत्वं, कोशादि अनुगृहीतत्वं, शिष्टप्रयुक्तत्वं च। अथवा संग्रहेण एवं वयं वक्तुं शक्नुमः त्रिकाल अबाध्यत्वं नाम सर्वेषु कालेषु भूतकाले भविष्यत्काले वर्तमानकाले च यत् समानं भवति तदेव शुद्धं रूपं। त्रिकाल अबाध्यत्वं त्रिषु कालेषु अपि यत् समानं भवति तदेव सः एव शब्दः साधुशब्दः इति वयं वक्तुं शक्नुमः। प्रायः सर्वेपि जानन्ति एव प्रसिद्धं व्याकरणशास्त्रं। अस्मिन् व्याकरणशास्त्रे त्रयः मुनयः प्रसिद्धाः। सूत्रकारः पतञ्जलि, सूत्रकारः पाणिनिः, तेन अष्टाध्यायी इति ग्रन्थः विरचितः। वार्तिकम् इति विरचितं कात्यायनेन अथवा वररुचिः इति तस्य नाम। कात्यायनः अथवा वररुचिः, सः वार्तिककारः। भाष्यकारः भगवान् पतञ्जलिः। एवम् एते त्रयः मुनयः त्रिमुनिव्याकरणम् इति उच्यते। सूत्रकारः पाणिनिः, वार्तिककारः वररुचिः, भाष्यकारः पतञ्जलिः। अतः एव प्रसिद्धः श्लोकः अस्ति, वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् इति। एवं व्याकरणशास्त्रे त्रयः मुनयः अत्यन्तं प्रसिद्धाः सन्ति। तेषां त्रयाणां मुनीनां व्याकरणनियमान् आश्रित्य एव वयं व्याकरणस्य अध्ययनं कुर्मः। एतावत्पर्यन्तं वयं शुद्धिकौमुदी इति ग्रन्थस्य प्रस्तावनारूपेण कांश्चन विषयान् वयं दृष्टवन्तः। अत्र इदानीं कतिचन उदाहरणानि पश्यामः। शुद्धिकौमुदी इति ग्रन्थस्य किमर्थं रचना जाता, शुद्धि कुत्र कुत्र अपेक्षिता इति कानिचन उदाहरणानि पश्यामः। पुरतः भवन्तः द्रष्टुं शक्नुवन्ति। नवदेहल्यां प्रचलिष्यमाणानां कविगोष्ठ्यां मूर्तिमहाभागः स्वरचितस्य कवनं सभायां पठयामास। उपप्रधानी श्रीमान् महाभागेन उद्घाटयामासुः। मार्च मासे प्रचलिष्यमाणे SSLC परीक्षायाः फलितांशः अद्य प्रातः सर्वेषु केन्द्रेषु प्रकटयामासुः। परीक्षाया विद्यार्थिन्याः अत्यधिकस्थाने लभ्यतमिति प्रकटनात् अवगम्यते। मासस्यास्य 15तमे दिनाङ्के फ्रांटियर मेल नामकस्य प्रतिष्ठित एक्सप्रेस रेल प्रातः 4 वादने भीकरदुरन्तं सम्भविष्यति। सचिवः दुरन्तस्थलं परिशील्य 1 लक्षरूप्यक परिहारधनं घोषयामासुः।
तथैव कस्मिंश्चित् पुस्तके एते प्रयोगाः दृष्टाः। ललाटोपरिस्थ प्रबल गोरालकभाराः गिरिपङ्क्त्युपरिस्थ वारिभाः इव लक्ष्यते। सा देव्याः पुनरवतरिता इत्येव लक्षिता। सा 25 वर्षीया तन्वी परीक्षाम् उत्तीर्णानन्तरम्। सा देव्याः पुनरवतरिता इत्येव लक्षिता। सा 25 वर्षीया तन्वी परीक्षाम् उत्तीर्णानन्तरम्। तद्दिने लज्जिताहं खेदिता च अन्तःप्रवेशनं सः नानुमितवान्। तथैव अन्यस्मिन् पुस्तके शास्त्रीमहोदयेन राक्षसतालिति नामकम्। अस्य कालः 4th शताब्दः। सः पुनीतः जातः। अनेकानां कष्टानां रघुनामकराजानं प्रतिपुरदक्षिणा देया इति एतादृशाः बहवः प्रयोगाः दृश्यन्ते। एतादृशानां प्रयोगाणां यदि परिष्कारः अपेक्षितः तर्हि अस्माकं भाषा शुद्धा भवेत्। भाषा यदि शुद्धा भवेत् तर्हि व्याकरणनियमाः अस्माभिः सम्यक् अवगन्तव्याः। तदर्थम् एषा शुद्धिकौमुदी प्रवृत्ता। अस्मिन् ग्रन्थे शुद्धिकौमुदी नामके अस्मिन् ग्रन्थे 11 अध्यायाः सन्ति। तथैव ग्रन्थस्य अन्ते परिशिष्टानि दत्तानि सन्ति। अभ्यासाः अपि दत्ताः सन्ति। प्रथमे अध्याये लेखनदोषाः, द्वितीये अध्याये रूपलिङ्गवचनादिदोषाः, तृतीये अध्याये स्त्रीप्रत्ययगतदोषाः, चतुर्थे अध्याये सुबन्ताः, पंचमे अध्याये विभक्तिः इत्यादयः, षष्ठे अध्याये क्रियापदानि, तत्र तिङ् रूपाणि कृदन्तानि, सप्तमे अध्याये त्वा इत्यादयः प्रत्ययाः, अष्टमे अध्याये समासः, नवमे अध्याये संख्या, दशमे अध्याये विशिष्टाः प्रयोगाः, एकादशे अध्याये भ्रमजनकाः प्राचीनाः प्रयोगाः। एतावन्तः विषयाः अस्मिन् ग्रन्थे संगृहीताः सन्ति। एतावत्पर्यन्तम् उक्तेषु विषयेषु कस्यापि सन्देहः अस्ति चेत् अथवा किमपि प्रष्टव्यम् अस्ति चेत् कृपया हस्तम् उत्तोलयन्तु। कस्यचित् प्रश्नः अस्ति? एकं क्षणं महोदय। इदं पुस्तकं संस्कृतभारत्या प्रकाशितं वा इति प्रश्नः। आं, शुद्धिकौमुदी इति पुस्तकं संस्कृतभारत्या प्रकाशितम्। अस्माकं जालपृष्ठे in our website, in the course description, there is a link which will show you the links. There are links for buying the book online. It is a book authored by Vidwan Janardana Hegade, published by Samskrita Bharati. It is available in all Samskrita Bharati outlets. You can also purchase it online, both from Samskrita Bharati India and from the Samskrita Bharati USA. Both those links are present in our website. मम संस्कृतभाषा अहं संस्कृतभाषा अधिकं नास्ति जानामि. My spoken in Sanskrit is not so good, so most of the words I see are like I can understand only some part of what you're speaking, but most of the time I am unable to understand certain, especially the lines, certain words like which
complex words. So, what I mean, can I take this course or? अत्र बहूनाम् एतादृशः सन्देहः भवेत्. So we understand that many people are rather hesitant about Samskrita सम्भाषणे अथवा संस्कृतस्य श्रवणे अवगमनं पूर्णतः भवति वा इति बहुनां मनसि एतादृशः सन्देहः भवेत्. We are aware that many people might have such things, but as a principal in the Vyoma labs or the Vyoma Samskrita Pathashala, we try to keep most of our courses, at least majority, in Sanskritam. And it is the feedback from many of our students that with time, if you persist for a few classes, it gets much better. Okay, initially, both because of our own hesitation or the lack of listening or speaking of Samskrita, even though we might feel it is difficult, it is the experience. Please trust me, we have conducted many courses and there are so many students who have come back after a few classes saying that they are able to understand Samskrita much better and speak also. It also increases the confidence because of the purely Samskrita atmosphere. Okay, yatra samskritenaiva bhashanam kriyate, punaha yatra samskritasya punaha punaha shravanena nishchayena avagamanam bhavati. Samskritam klishta bhasha naiva. The only difficulty in Samskrita is that we are not exposed to it as we are to English. So we might feel it is easier if it is in English. Kintu vastutah kim bhavati? Vastutah samskritasya jnanam kathinam bhavati. यतोहि वयं भाषामेव अध्येतुं प्रवृत्ताः. तत्रापि शुद्धिकौमुदी इत्ययं ग्रन्थः संस्कृतभाषायां ये दोषाः सन्ति तेषां परिष्काराय पुनश्च शुद्धायाः भाषायाः प्रयोगार्थमेव अस्ति. So the whole purpose of this text is to refine Samskrita. So if we are scared of Samskrita, we will not be able to use Samskrita or refine it. तेन कारणेन प्रायः संस्कृतेनैव भाष्यते. कदाचित् कस्यचित् पदस्य अवगमनं न भवति अथवा किञ्चित् वाक्यं न अवगम्यते चेत् आङ्ग्लभाषा पृच्छन्तु किञ्चिदिव आङ्ग्लेन वदामः. किन्तु अस्माकं प्रार्थना अस्ति पुनः पुनः शृण्वन्तु. We will upload all these classes again. You keep listening to it so that you will be able to understand it much better and also be able to express yourselves in Samskrita. Iti prarthana. Don't get this by the first class. Samskritam sulabhameva sulabhataya avagantum api shakyate. Kinchit prayatnam kurvantu. किञ्चित् अग्रे गच्छामः. प्रथमे अध्याये लेखनदोषाः इति विषयः अत्र स्वीकृतः अस्ति. प्रायः वयं सर्वे संस्कृतभाषया लेखनं कुर्मः. यदा संस्कृतभाषया देवनागरी लिप्या लिखामः बहुधा तत्र दोषः भवति. कः सः लेखनदोषः इति चेत् अत्र पश्यामः. बालः गृहम् आगतवान् इति वयम् एवम् अशुद्धं लिखामः. गृहम् इत्यत्र हकारस्य अनन्तरं मकारः अस्माभिः लेखनीयः. मकारलेखनं तत्र करणीयं. यतः अग्रे आ इति स्वरः अस्ति. अन्यद् उदाहरणं रामः फलम् इच्छति. इच्छति इति अग्रे स्वरः अस्ति इति कारणतः फलम् इत्यत्र मकारः अस्माभिः लेखनीयः. तथैव रामं वन्दे. अत्र मकारः अस्ति खलु. रामम् इत्युक्ते एतदपि अशुद्धमेव. अत्र अनुस्वारः अस्माभिः लेखनीयः. रामम् इति अनुस्वारः लेखनीयः. तथैव गुरुं नमामि. न इति व्यञ्जनम् अग्रे अस्ति. अतः पूर्वम् अनुस्वारः लेखनीयः. कः नियमः अनुस्वारलेखनस्य इति चेत् अनुस्वारात् स्वरे परे मकारः लेखनीयः. यदि अग्रे स्वरः भवति तदा अनुस्वारः लेखनीयः. यदि अग्रे स्वरः भवति तदा मकारः लेखनीयः. अग्रे यदि व्यञ्जनं भवति
अनुस्वारः लेखनीयः इति एषः मकारलेखनस्य सामान्यः नियमः। शुद्धं रूपं वयमत्र द्रष्टुं शक्नुमः। बालः गृहम् आगतवान्। अग्रे आ इति स्वरः अस्ति, अतः गृहम् इत्यत्र मकारः लेखनीयः। तथैव रामः फलम् इच्छति इत्यत्र फलम् इत्यत्र अर्धमकारः अस्ति, यतः अग्रे स्वरः इ इति स्वरः अस्ति। तथैव रामं वन्दे इत्यत्र व इति व्यञ्जनाक्षरमस्ति, अतः अनुस्वारः रामम् इति अनुस्वारः लेखनीयः। गुरुं नमामि इत्यत्र न इति अग्रे व्यञ्जनमस्ति, अतः गुरुम् इत्यत्र अनुस्वारः लेखनीयः। इति मकारलेखनस्य विषये एषः सामान्यः नियमः। एषः कश्चन अभ्यासः इदानीं पाठितस्य विषये। एतत् अत्र शुद्धं वा अशुद्धं वा इति अस्माभिः चयनं करणीयं। शुद्धं रूपं चिनुत। बालः गृहम् आगतवान्। अत्र एतत् गृहम् आगतवान् इत्यत्र गृहम् अर्धमकारः लेखनीयः आसीत्, तत्र अर्धमकारः न लिखितः, अनुस्वारः लिखितः, अतः एतत् अशुद्धम् इति वयं जानीमः। तथैव रामः फलम् इच्छति। एतत् शुद्धं वा अशुद्धं वा इत्युक्ते एतत् शुद्धं, यतः अग्रे स्वरः अस्ति, इच्छति इत्यत्र इ इति स्वरः अस्ति, अतः पूर्वम् अर्धमकारः लिखितः इति एतत् शुद्धम्। तथैव रामं वन्दे। रामं वन्दे इत्यत्रापि अग्रे व इति व्यञ्जनमस्ति, अतः पूर्वम् अनुस्वारः लिखितः इति एतत् शुद्धम् अस्ति। गुरुं नमामि। एतदपि शुद्धम् अस्ति, यतः गुरुम् इत्यत्र अनुस्वारः लिखितः, यतः अग्रे न इति व्यञ्जनाक्षरम् अस्ति। सुरेशः क्रीडाङ्गणं गतवान्। एतत् अशुद्धम्, यतः क्रीडाङ्गणम् इत्यत्र अनुस्वारः लेखनीयः आसीत्। किमर्थं लेखनीयः? अग्रे ग इति व्यञ्जनाक्षरमस्ति, अतः अत्र अनुस्वारः लेखनीयः आसीत्, न लिखितः, अर्धमकारः दोषः। अहं गृहं गच्छामि। अत्र गृहं गच्छामि इति शुद्धमेव अस्ति, अग्रे गकारः अस्ति, अतः अनुस्वारः लिखितः, किन्तु अत्र अशुद्धं दृश्यते। अहम् इत्यत्रापि अनुस्वारः लेखनीयः। तथैव सीता पाठं पठति। अत्र पाठम् इत्यत्र अनुस्वारः लेखनीयः। भवान् फलं खादतु। फलम् इत्यत्र अनुस्वारः लेखनीयः, यतः खा इति व्यञ्जनाक्षरमस्ति, अतः अत्र अनुस्वारः लेखनीयः। रमेशः विद्यालयं गच्छतु। एतत् शुद्धं वाक्यम् अस्ति। अहं लिखामि। एतदपि शुद्धं वाक्यम् अस्ति। अस्मिन् यत् वयं पुरतः पश्यन्तः स्मः, एतानि शुद्धानि रूपाणि दत्तानि सन्ति। अद्यतनं पाठं वयमत्र समापयामः। ततः पूर्वं प्रश्नाः ये सन्ति तान् शृणुमः। बालकृष्णन् महोदय। अहं शुद्धं वस्त्रम् इच्छामि। अहं शुद्धं वस्त्रम् इच्छामि। For the first aham shuddham shoe comes. And vastram shuddham vastram ichchami. For where should you put ardha ma or full ma? Will you show it in अनुस्वारः? शुद्धम्, अतः अनुस्वारः। इच्छामि इति
अग्रे स्वरः अस्ति अतः अर्धमकारः ईतः पूर्वम् अर्धमकारः उत्तमम् उत्तमम् उत्तमं धन्यवादः रघुवर्मा महोदय नमस्ते महोदय शृणोति वा श्रूयते महोदय मम प्रश्नः अस्ति अत्र नियमः अनुस्वारात् स्वरे परे मकारः एव लेखनीयः न तु अनुस्वारः एषः साधारणनियमः इति भवान् उक्तवान् कस्य व्याकरणसूत्रस्य आधारेण एषः नियमः अस्ति अतः सूत्रं मया न उक्तं तत्र मोनुस्वारः इति सूत्रम् अनुस्वारस्य अनुस्वारविधायकं सूत्रं मान्तस्य पदस्य अनुस्वारः स्यात् इति सूत्रस्य अर्थः अग्रिमकक्षायां पुनः स्मारणावसरे तत् सूत्रमपि उक्त्वा वयं अग्रे पठामः अत्युत्तमं महोदय एकः अन्यः प्रश्नः अस्ति अर्धमकारः इति श्रूयते मकार व्यञ्जनमस्ति अकार इति स्वरः अस्ति मकारे मा इति वदामः चेत् म इति व्यञ्जनमस्ति अकारः अपि अस्ति तर्हि अर्धमकारः इति किमर्थम् उच्चारणसौकर्यं भवतु इति तथा वदामः मु इति लेखनीयम् इत्येव तात्पर्यम् आमां तत् सत्यमेव परन्तु अर्धमकारः इति वदामः चेत् तेन जनाः चिन्तयन्ति अर्धमकारः इति एकम् अक्षरमस्ति इति तदेव व्यवहारः तथा क्रियते स्पष्टज्ञानाय एव अस्तु महोदय मकारः तु व्यञ्जनमेव म इति एव इति लेखनीयम् अस्तु धन्यवादः शिवराम महोदय नमो नमः श्रूयते वा श्रूयते अनुस्वारानन्तरं व्यञ्जनम् अस्ति तदा अनुस्वारस्य उच्चारणं मकार एव करणीयः वा तद्वर्गीय परसवर्णः अनुनासिकः करणीयः वा द्वौ योग्यौ स्तः अत्र परसवर्णः इति न भवति उच्चारणे अनुस्वारः एव उच्चारणीयः अनुस्वारस्य उच्चारणं मकारवत् भवेत् वा परसवर्णस्य अन्यानि उदाहरणानि सन्ति अत्र सर्वत्रापि अनुस्वार मकारवत् एव उच्चारणं करणीयं गृहं गच्छामि अत्र हकारोत्तर मकार उच्चारणं करणीया वा ङ ङ इत्यस्य उच्चारणं करणीयं गृहं इति मकारसदृशः एव उच्चारणीयः मकारसदृशः एव करणीयः धन्यवादः वृन्दा महोदय हरि ओम् No, I don't have any question. Thank you. मालकोण्डय्य महोदय हरि ओम् नमो नमः हेग्डे महोदय वदतु महोदय नमो नमः सौम्य महोदय अपि महानन्दः महोदय अद्य भवान् शुद्धकौमुदी कक्षा प्रारम्भं कृतवान् इतोपि भवान् संस्कृतभारत्याः मुख्यः अपि अहं ज्ञातवान् महानन्दः अनन्तरं लघुप्रश्नः अस्ति सकलः शकलः इत्युक्ते अर्थः सकलः इत्यस्य अर्थः सर्वम् इति सकलं इति वदामः प्रसिद्धं सर्वं शकलः इत्यस्य अर्थः शिलाखण्डः इति इति अतः तादृश अर्थवैपरीत्यं मास्तु इति तदर्थं व्याकरणम् अध्येतव्यम् शिलाखण्डः सर्वं धन्यवादः महोदय